वशम् मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथम् सहस्रनाम स्तोत्रम् यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानां आदिभूताय भूभृते विष्णवे प्रभविष्णवे वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषतः युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कर्मर्चन्तः प्राप्नुर्युर्मानवः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जापन्मुच्यते जन्तु जन्म संसार बन्धनात् भीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतद्भवो भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चे नरः सदा परमं जो महत्तेजः परमं जो महत्तपः ब्रह्म परमं च परायणं पवित्राणां पवित्रं जो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां जोऽव्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादिजुगागमे यस्मिंश्च प्रलयं जानति पुनरेव जुगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते
विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् जानी नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णुर्वसर्तारो भूतभव्य भवप्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षत्रज्ञोऽक्षर एव च योगयोगविदं नेता प्रधान पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुर्भूतगिर्निधिरव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्ष्यो महाश्वनः अनादिनिधनो धाता विधता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्तुष्टः स्थविष्ठः स्थविरो ध्रुवः
विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत्सुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः श्रीपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधारः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रं सुरभास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुशुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पावनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः जुगादिकृज्जुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टिष्टः शिखण्डी नाहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अर्च्युतः प्रार्थितः प्राणः प्राणदो वासवानुजः अपाग्निधीरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्धाधरो धूर्ज्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौरिर्जनेश्वरः अनुकूलः सटावर्तः पद्मपद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्ष्यो गरुडध्वजः अतुलः शरभो भीमः सामयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः सुभक्षणः रामो वीरातो मार्गुनेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तवायुरघोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्ठो भूर्धर्मजूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहारो जितक्रोधो वीरबाहुर्विदारणः श्वामनः शोभशो व्यापी नैकात्मा नैककर्मकृत् वश्चरो वश्चलो वश्चिरत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधता कृतलक्षणः गभस्तिनेमि सत्त्वष्टः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभूद्गुरुः उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतकृद्भुक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृत
विकृतात्मा शङ्खताक्ष विकृत्शिवः श्रीवश्य वक्ष्य श्रीवासः श्रीपतिः श्रीमदाम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमल्लोकोत्रयाश्रयः स्वक्ष्यः स्वङ्गः शतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरानिशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरातः प्रद्युम्नो मितविक्रमः कालनेमी निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्दिश्य वपुर्विष्णुर्वीरनन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मो ब्रह्मा विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाकामो महाकर्मा महातेजा महोरगः महाक्रतुर्महाजज्वा महाजज्ञो महाहविः स्तभ्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिरनामयः मनोजवस्तिष्ठकारो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसु मनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो जदुसृष्टः सन्निवासः स्वयामुनः भूतवासो वासुदेवः सर्वशो नीलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकामूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः सवाकः किञ्चिदत्परमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरहावेशमः शून्यो भूतशिरजलश्चलः अमानिमानदो मन्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजोगृशो द्युतिधारः सर्वशस्त्रभृताङ्गरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरवासो दुरारिः शुभाङ्गो लोकशारङ्गः शोदन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्कवाजशनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रादो महागर्भो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः शूलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रधोदुम्बरो शुद्धश्चाणुरन्ध्रनिषूदनः सहस्रार्ची सप्तजिह्वः
भुक् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः आरुद्रः कुण्डली चक्रे विक्रम्योर्जित शासनः सप्ततेगः सप्तसाहसे शिरः सर्वरीकरः अक्रूरः पेषणो दक्ष्यो दक्षिणः क्षामिणाम्बरः विद्युत्कामो वीतभयः पुण्यश्रावणकीर्तनः उत्तराणो दुष्कृतिः पुण्यदुःस्वप्ननाशनः विरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तस्त्रिजितमन्युभयापः चतुरस्रो गभीरात्मा वीरिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः शूभिरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमो पराक्रमः आधारानीलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वोगः सत्पथाचारः प्राणदः प्राणवः पणः प्रमाणं प्राणनीलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वो विवेकात्मा जन्म मृत्यु जरादिगः भूर्भुवः स्वस्त्वरुस्तारः सविता प्रापितामहः जज्ञो जज्ञपतिर्जज्वा जज्ञङ्गो जज्ञवाहनः जज्ञभृज्जज्ञकृज्जज्ञे जज्ञभुक् जज्ञसाधनः जज्ञन्तकृज्जज्ञगुह्यमन्नमन्नाद एव च आत्मजोनिः स्वयं जातो वैखनः सामगायनः देवकीनन्दनः षष्ठाखेतिशः पापनाशनः शङ्खबृन्नन्दके चक्रे सार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ सर्वप्रहरणायुधः ॐ नमः इति इतिदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नं सहस्रदिव्यनाम शेषेण प्रकीर्तितम् य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सोमृत्रेह च मानवः वेदान्तगो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः शोकमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मं मर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी
जराव्याधि भयं नैवोपजायते। इमं स्तवमधीयानः श्रद्धाभक्तिसमन्वितः युज्यतात्मा सुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः। न क्रोधो न च माश्चर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। दौसचन्द्रार्कनक्षत्रा खङ्दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः। ससुरासुरगन्धर्वं सजाक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षत्रं क्षत्रज्ञ एव चः। सर्वगमनमाचारः प्रथमं परिकल्पते आचार्यप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवम्। योगज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदः शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकानां व्याप्य भूतात्मा भुङ्क्ते विश्वभोगव्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद् च इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरं अजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं न ते जानन्ति पराभवम्। भजन्ति ये पुष्कराक्षं न ते जानन्ति पराभवम्। न ते जानन्ति पराभवम्। ॐ तत्सदिति श्रीमहाभारते शतसहस्रं संहितायां वैयासिक्याम् अनुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम्